शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ शीं ह्रीं क्लीं
ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं
गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं
गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं
गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं
गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरदत् सर्वजनं मे वसमानये स्वाहा।